स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। अद्य वयम् अष्टम्यां कक्षायां क्षितौ राजते भारत स्वर्णभूमिः इति पाठस्य अभ्यासं सम्पादयामः। My dear students, welcome to online classes. Today we are going to have the discussion on the textual exercises of the lesson Kshitau Rajate Bharata Swarnabhumi. So before that, I am going to read as a model reading the complete poem. Supurnam sadaivasti khadhyanna bhandam nadinam jalam yatra piyusha tulyam इयं स्वर्णवद् भाति शस्यैर्धरेयं क्षितौ राजते भारत स्वर्णभूमिः त्रिशूलाग्निनागैः पृथिव्यस्त्रघोरैः अणूनां महाशक्तिभिः पूरितेयं सदा राष्ट्ररक्षारतानां धरेयं क्षितौ राजते भारत स्वर्णभूमिः इयं वीरभोग्या तथा कर्मसेव्या जगद्वन्दनीया च भुः देवगेया सदा पर्वणामुत्सवानां धरेयं क्षितौ राजते भारत स्वर्णभूमिः इयं ज्ञानिनां चैव वैज्ञानिकानां विपश्चिज्जनानाम् इयं संस्कृतानां बहूनां मतानां जनानां धरेयं क्षितौ राजते भारत स्वर्णभूमिः इयं शिल्पिनां यन्त्रविद्याधराणां विषक्शास्त्रिणां भुः प्रबन्धे युतानां नटानां नटीनां कवीनां धरेयं क्षितौ राजते भारत स्वर्णभूमिः वने दिग्गजानां तथा केसरीणां तटीनां इयं वर्तते भूधराणां शिकीनां शुकानां पिकानां धरेयं क्षितौ राजते भारत स्वर्णभूमिः। अत्र शब्दार्थाः दत्ताः सन्ति। मेदिनी पर्वणाम् उत्सवानाम् इदानीम् अभ्यासं प्रति चलामः। प्रथमः अभ्यासः अस्ति प्रश्नानाम् उत्तराणि एकपदेन लिखत। प्रथमः प्रश्नः आशुतोष यादव उत्तरं वदतु। इयं धरा कैः स्वर्णवत् भाति। इयं धरा कैः स्वर्णवत् भाति। आशुतोष जानाति वा उत्तरं? नो सर पीयूषतुल्यं पश्यतु कैः स्वर्णवत् भाति। कैः शस्यैः कुत्र? अत्र उत्तरमस्ति शस्यैः। शस्यैः इयं स्वर्णवत् भाति। अग्रे चलामः। द्वितीयः प्रश्नः अस्ति शोभन् आदित्यः उत्तरं वदतु। भारत स्वर्णभूमिः कुत्र राजते? क्षितौ। क्षितौ उत्तमम्। अनन्तर प्रश्नः पिहु। इयं केषां महाशक्तिभिः पूरिता? इयं केषां महाशक्तिभिः पूरिता? अणूनां महाशक्तिभिः पूरिता। अणूनां समीचीनम् उत्तमम्। अनन्तर प्रश्नः अस्ति श्रेयांश वदतु भोः। इयं भूः कस्मिन् युतानाम् अस्ति? इयं भूः कस्मिन् युतानाम् अस्ति? श्रेयांश भरद्वाज पश्यतु प्रदर्शयामि। कस्मिन् युतानाम्? श्रेयांश भरद्वाज उत्तरं वदतु भोः। अत्र प्रदर्शितम् अस्ति। कस्मिन् युतानां? प्रबन्धे युतानां। प्रबन्धे युतानाम् अस्ति। ततोपि अग्रे अनन्तर प्रश्नः अस्ति अत्र किं सदैव सुपूर्णम् अस्ति? ध्रुवकुमारः अत्र किं सदैव
सुपूर्णमस्ति. फर्स्ट स्टैंजा. सुपूर्णं सदैवास्ति. सर सलै सर. हाँ वदतु. सर खादन्न बापत. खाद्यान्न भाण्डं. खाद्यान्न भाण्डं. किम् अत्र सुपूर्णमस्ति? खाद्यान्न भाण्डम्. अग्रे चलामः. द्वितीयः अभ्यासः. समानार्थकपदानि पाठात् चित्वा लिखता. पृथिव्याम् इत्यत्र क्षितौ पर्वतेषु त्रिलोक्यम् इति अस्ति. उत्तरं किम्? उत्तरं भवति क्षितौ. क्षितौ इति उत्तरम् अस्ति. क्षितौ. समीचीनम्. सुशोभते इत्यत्र इत्यस्य समानार्थकपदम् भाति. भाति. समीचीनम्. भाति. Sir, what is the meaning of Shobhate? सुशोभते. शोभते शैन्स्. भाति नाम प्रकाशते इत्यर्थः. भा नाम प्रकाशः. भाति. भास्करः इति वदामः खलु. भारतम् इत्यस्यापि अर्थः एवमेव. भा रतं. भा नाम प्रकाशः. रतं नाम तत्र स्थितम् इत्यर्थः. प्रकाशे सदा अनुवर्तते इति भारतं. भाति शोभते इत्यर्थः. बुद्धिमताम्. बुद्धिमान् कः भवति? पंडितः. बुद्धिमान्. विपश्चित् जनानां. विपश्चित् जनानाम् इति अस्ति. मयूराणाम्. मयूराणाम्. शिकीनां. शिकीनां. सम्यक्. अनेकेषां. बहूनां. बहूनां. सम्यक्. उत्तमम्. अनेकेषाम् इत्यस्य अर्थः बहूनाम् इति अस्ति. अग्रे चलामः. श्लोकांशमेलनं कृत्वा लिखता. त्रिशूलाग्निनागैः पृथिव्यस्त्रघोरैः अणूनां महाशक्तिभिः पूरितेयम्. अणूनां महाशक्तिभिः पूरितेयम्. इज इट करेक्ट? Yes. यस. सदा पर्वणाम् उत्सवानां धरेयम्. शितौ क्षितौ राजते भारत स्वर्णभूमिः. समीचीनम्. वने दिग्गजानां तथा केसरीणां तटीनां वर्तते भूधराणां. तटीनां इयं वर्तते भूधराणां. समीचीनम्. सुपूर्णं सदैव अस्ति खाद्यान्नभाण्डं. नदीनां जलं यत्र पीयूषतुल्यम्. नदीनां जलं यत्र पीयूषतुल्यं. सम्यक्. इयं वीरभोग्या तथा कर्मसेव्या जगद्वन्दनीया जगद्वन्दनीया च भूदेवगेया. उत्तमम्. उत्तमम्. चित्रं दृष्ट्वा पाठात् उपयुक्तपदानि गृहीत्वा वाक्यपूर्तिः क्रियताम्. So from this you have to take the sentences from the lesson. अत्र चित्रे एका डैश वहति. नदी. अत्र एका इति प्रथमा विभक्ति अस्ति खलु. एका इज ए विशेषण. सो नदी वहति. एका नदी वहति. नदी डैश निस्सरति. रिवर फ्लोज फ्रॉम द माउंटेन. एतत् किमस्ति? पर्वतात्. भूधरेभ्यः. भूधरेभ्यः निस्सरति. पर्वतात्. पर्वत इति पुस्तके नास्ति. भूधरा. भूधरेभ्यः. भूधरात् एकः नास्ति. पर्वतः. Can we write अनुरेभ्यः? भूधरेभ्यः. प्लीज राइट भूधरेभ्यः.
नद्याः जलं डैश भवति. How is the river water? पीयूषतुल्यम् पीयूषतुल्यं भवति. Good. शस्य सेचनं भवति. कुत्र शस्य सेचनं भवति? नदीजलेन नदीजलेन शस्य सेचनं भवति. ओके. भारतः डैश भूमिः अस्ति. So your voice is breaking. Internet is not constant here. It is स्वर्णभूमि सर स्वर्णभूमिः भारतः स्वर्णभूमिः अस्ति. Sir, what was the answer of the previous question? Which one? Fourth one. शस्य सेचनं Yes, भवति. नदी जलेन शस्य सेचनं भवति. अत्र Sir, what is the meaning of Shasya Sechanam? शस्य नाम this plants. सेचनं means sprinkling. शस्यैर्धरेयं नदीनां जलं यत्र पीयूषतुल्यं. शस्यः plants. सेचनं नाम sprinkling. सम्यक्. Yes, sir. सम्यक् उक्तवान्. अग्रे चलामः. सारी चित्राणि दृष्ट्वा मञ्जूषातः उक्तपदानि क्षम्यतां गृहीत्वा वाक्यपूर्तिः क्रियताम्. What is this? Missile, sir. Missiles. किं वदामः? अस्त्राणां त्रिशूलाग्निनागैः. एतत् किमस्ति? क्षिपणिः. एतत् किं? क्षिपणिः. Tipani. Atra, but they have given you the words. You can see now. अस्त्राणां भवति. अस्त्राणि सैनिकाः. प्रयोगः उपग्रहाणाम् इति अस्ति. अत्र भवन्तः चित्राणि पश्यन्तु. These are all the missiles. This is the tanker. This is the satellite. Astranam means weapons. Bhavati happens. Astrani weapons. Astrani is weapons. Astrana means weapons. Apostrophes. Sainikaha soldiers. Prayogaha use upagrahanam. With these words you have to fill these with sentences. Sir, what is Upagrahana? Upagraha satellites. satellite Upagrahana means satellites. पश्यामः. प्रथमं वाक्यम्. अस्मिन् चित्रे डैश दृश्यन्ते. डैश दृश्यन्ते. अस्त्राणि. करेक्ट. नेक्स्ट. एतेषाम् अस्त्राणां डैश युद्धे भवति. प्रयोगः युद्धे भवति. भारतः एतादृशानां डैश प्रयोगेण विकसितदेशः मन्यते. अस्त्राणां समीचीनम्. अत्र परमाणुशक्तिप्रयोगः अपि भवति. आधुनिकैः अस्त्रैः अस्मान् शत्रुभ्यः रक्षन्ति. सैनिकाः रक्षन्ति खलु. सैनिकाः रक्षन्ति. डैश सहायतया बहूनि कार्याणि भवन्ति. उपग्रहाणाम्. All of you understood the meaning of all the sentences? yes sir Yes. अग्रे चलामः. चित्रं दृष्ट्वा संस्कृते पंचवाक्यानि लिखता. This is the main exercise which you will be having in the next final exams. You will be getting this. चित्रं दृष्ट्वा पंचवाक्यानि लिखता. First of all, please understand the picture. This is the picture of which festival? Diwali sir Diwali festival. First, there are two types of writing the picture. First, you write what you see.
Then you can write what you do on this. You can imagine something. First, you can say first this, in this picture which festival is depicted? Diwali festival Diwali. is depicted. अस्मिन् चित्रे दीपावली दीपावली उत्सवः चित्रितः. अस्मिन् चित्रे दीपावली उत्सवः चित्रितः अस्ति. You can assume her as a mother, father, son and daughter. Is it? So you can write that अस्मिन् चित्रे चत्वारः परिवारजनाः सन्ति. अत्र चत्वारः परिवारजनाः सन्ति. माता mother lamps the light. She is lighting the lamp. Mata deepam prajwalayati. Mata deepam prajwalayati. Putri api deepam prajwalayati. Putraha spotakaihi kridati. Crackers. See, he is playing with the crackers. Putraha spotakaihi kridati. Pita putrena saha asti. Pita putrena saha asti. Deepavali parva. Deepavali utsavaha. Sarvesham priya utsavaha bhavati. Like that, you can write your own sentences. Can each one of you tell one sentence? Vadantu. Sir, putri mata sahayata krutavati. Putri matuhu sahayatam krutavati. Samichin. Yes, others? Yes, now I will give you sentence in English. You can tell it in Sanskrit. All are wearing new dress. All are wearing new dress. Sarvam navavastram. Sarvam. Sarve. Sarve navavastra dharayati. धारयन्ति बहुवचने अस्ति खलु. सर्वे नूतनं वस्त्रं धारयन्ति. नववस्त्रं धारयन्ति. शुद्धम्. Then mother is having lamps in her hand. This one. Matuhu. Mata sthalika upari deepam Deepaha स्थापयति. स्थापयति. Samichinam. Uttam. So lamps are kept in line. Lamps are kept in line. What is the sandhi in Deepavali? Deepa adhikam avalihi Deepavalihi. Avali means Swarna Dirgha Sandhi. Swarna Dirgha Savarna Dirgha Sandhi. Avali means it is in the line. The bunch of lights. That's why it is called Deepavali. Deepaha avalyam santi. Iti Deepavalihi. Agre chalamaha. Antima abhyasaha prayaha. Pashyantu. This is about Rakhi festival. All of you know, the brother and the sister are celebrating their Rakhi festival. So about the Rakhi festival, you can write some 5 sentences. Again, the exercise is given to write the picture about. All of you please write these exercises and WhatsApp so I can check. Otherwise, we will discuss it in the next class.
So there are many. These three pictures. Understood? One is of the forest. In the forest you can see peacock, tiger, deer and the birds chirping. About this you have to write 5 sentences. Again about the festival of Rakhi festival. Rakhi, sir. So this is the Bhagini Agrajaha. Agrajaha means brother, Bhrata. Bhagini, Ikaranta Shabda asti. So you can take it as a Agraja because Akaranta Pullinga is there. Bhrata, if you take Bhratru Shabda, Rukaranta it will be there, which will be very difficult for you to use the Bhratru Shabda. So please use Agraja Shabda. Agraja means brother. Elder brother is called as a Agraja. And these are all this is a gift. So what we call for gift? Upahar, sir. Upahar. Correct. Then Raksha Sutram. Rakhi. What we call? Raksha Sutram. Bhagini Raksha Sutram Badnati. Bhrata Upaharam Dadati. Like that you can write your own sentences.